दुर्गा भवानी नाम देवत्या है आदित्य नाम देवस्य क्षणस्त्रय धैर्य भय आरोग्य परियाभि मनवंत्याष्टकाम्या धवदुर्गद्धौ अस्रोजमानोजमानस्य पंचलोकोत्रोद्भवस्य पूर्णचन्द्रनाम नाम देवस्य लक्ष्मीकटाधो नाम देवत्या है अस्रोजमानोजमानस्य चन्द्रकलोकोत्रोद्भवस्य शनहमन्तराम नाम देवस्य विजयलक्ष्मी नाम देवत्या है विजयलक्ष्मी नाम देवत्या जय नाम देवस्य हरिधगोर्य वेंकटनाथ श्रीनाम देवत्या है पकड़िकलोकोत्रोद्भवस्य अप्पारावनावधेस्य स्वयंवरनावधेवत्या है इक्ष्वाकुगोत्रोद्भवस्य रविकुमारनावधेस्य सुजातनावधेवत्या है धातृलग्नावधेवत्या धातृनन्दनावधेवत्या है कुलोत्रोद्भवस्य वीरैलोकनावधेस्य राणीनावधेवत्या है कोलालगोत्रोद्भवस्य शंकरनावधेस्य चट्नेलगोत्रस्य संगैनावधेस्य शान्तनावधेवत्या है कोतलोलगोत्रस्य कृष्णावधेस्य पद्मावधेनावधेवत्या है आदिनागोत्रस्य कालेश्वरावधेस्य लक्ष्मीनावधेवत्या है कुलोत्रोद्भवस्य पदानावधेस्य नागमनावधेवत्या वेणोलगोत्रस्य सत्यनारायणावधेस्य जिदानावधेवत्या है रघुभद्रगोत्रस्य नरेन्द्रनावधेस्य सीतामहालक्ष्मीनावधेवत्या कमलोलगोत्रस्य वेंकटेश्वरनावधेस्य रामलक्ष्मीनावधेवत्या देवगोत्रस्य देवगोत्रस्य सत्यनारायणावधेस्य राणीनावधेवत्या विपुलगोत्रस्य कान्तिकुमारनावधेस्य सरितानावधेवत्या विडलागोत्रस्य तुलारामनावधेस्य कनकदुर्गाकुमारनावधेवत्या वसन्तगोत्रस्य विकिरणनावधेस्य लक्ष्मीनावधेवत्या विजयवालगोत्रस्य विजयवालगोत्रस्य सान्त्यनावधेवत्या जयवालगोत्रस्य गायवालनावधेस्य रुक्मिणीनावधेवत्या जयवालगोत्रस्य सत्यनारायणावधेस्य प्रवीरनावधेवत्या पुत्रगोत्रस्य राजमनावधेवत्या जयवदनावधेस्य अनुषानावधेवत्या पुत्रगोत्रस्य कोण्डारनावधेस्य रुणानावधेवत्या नकुलगोत्रस्य कोटिनावधेस्य राजमनावधेवत्या कोटगोत्रस्य वेंकटेश्वरनावधेस्य दयसरज्योतिनावधेवत्या कोटिनगोत्रस्य जानावधेवत्या आदिलक्ष्मीनावधेवत्या वाल्कटवालगोत्रस्य इन्द्रानावधेवत्या त्रिवालयवायनावधेवत्या लोटगोत्रस्य वेंकटेश्वरावधेस्य लतानावधेवत्या लोटगोत्रस्य रामकोटेश्वरनावधेस्य कवितानावधेवत्या रम्भागोत्रोद्भवस्य तपागोत्रस्य सत्यनारायणावधेस्य वाणीश्रीनावधेवत्या वसुगोत्रस्य अर्घ्यवर्धननावधेस्य आदिदेव्यानावधेवत्या आदिगोत्रस्य सत्यनारायणावधेस्य रविकुमारनावधेवत्या विडवालगोत्रस्य प्रवीणकुमारनावधेस्य सूर्यकान्तनावधेवत्या फलगोत्रस्य शान्तनावधेस्य सर्वजनावधेवत्या नवलगोत्रस्य वेंकटेश्वरावधेस्य वेंकटारनावधेवत्या पद्मनाभगोत्रस्य जयजनावधेस्य नागकृष्णनावधेवत्या काश्यपगोत्रस्य मुरलीमोहनावधेस्य नागलक्ष्मी पद्मावतीनावधेवत्या विठ्ठलगोत्रस्य मोहननावधेस्य पद्मावतीनावधेवत्या जयगोत्रस्य लक्ष्मीनावधेस्य लक्ष्मीनावधेवत्या परागोत्रस्य विजयनावधेस्य सत्यवदनावधेवत्या रत्नगोत्रस्य वेंकटकुमारनावधेवत्या प्रवल्लभनावधेवत्या भोगेश्वरायनावधेस्य अम्बलगोत्रस्य रमानावधेस्य रागेश्वरनावधेस्य पुलगोत्रस्य नागेश्वरावधेस्य रामराज्यनावधेवत्या మీ గోత్రం చెప్పండి అమ్మా కనకాసన ఋషిగోత్రోద్భవस्य మీ పేరు అమ్మా వినయ్ కుమార్ నామధేस्य సుధారాయణ నామధేయ అక్షయ కృష్ణ నామధేस्य అందరూ కూర్చోండి సాగంబానాం అశోకనివాసోయవారస్య తిన్నలవత్రస్య నిరవాదనామధేయ కోటేశ్వరీ నామధేయ మంజులవత్రస్య శ్రీవాదనామధేయ రాజలక్ష్మీనామధేయ అంబాలవత్రస్య సత్యనారాయణనామధేయ విజయలక్ష్మీనామధేయ నవలవత్రస్య వెంకటేశ్వరామధేయ తునిలకుమారనామధేయ మోహననామధేయ రాఘవనమస్య నిప్పలవత్రస్య పారజలక్ష్మీనామధేయ త్రిలతానామధేయ విడవాలవత్రస్య శ్రీనివాసనామధేయ త్రియేంద్రనామధేయ అక్షరవత్రస్య నాగేశ్వరనామధేయ నాగమనామధేయ विप्लवत्रस्य जयनागेश्वरनामधेस्य सनीतनामधेय जगवत्रस्य कुमारनामधेस्य काव्यनामधेय हरनामधेस्य वेंकटरामनामधेस्य वाणीनामधेय भवनामधेस्य वेंकटेश्वरनामधेस्य जयदेवनामधेय विडवालगोत्रस्य वेंकटेश्वरनामधेस्य कुमारनामधेस्य विजयलक्ष्मी जयदेवनामधेस्य भारतीनामधेय भागवतस्य वेंकटलक्ष्मीकुमारनामधेय हरिजनामधेस्य नन्दलक्ष्मीनामधेस्य जगन्नाथस्य कृष्णानामधेस्य भागनामधेय कमलनामधेस्य राघवेन्द्रनामधेस्य कुमारनामधेय पुत्रनामधेस्य वेंकटगौरीनामधेस्य श्रीवेणीनामधेय नामधेय रामारावनामधेस्य वीरराघवनामधेय कमलनामधेस्य नागराजनामधेस्य नागराजनामधेय कमलनामधेस्य वीरराघवनामधेस्य कुलमनामधेय पटिवलगोत्रस्य भास्करनामधेस्य विक्रमनामधेय वेंकटगौत्रस्य रामकृष्णनामधेस्य प्रवीरनामधेय गाजनामधेस्य रामाजनामधेस्य जयचक्रवर्तस्य भवनामधेय पटिवलगोत्रस्य भास्करनामधेय लुटावनामधेस्य लक्ष्मीनामधेय कमलनामधेस्य हरिकृष्णनामधेस्य लक्ष्मीनामधेय जयलक्ष्मणस्य श्रीनामधेस्य कुमारनामधेय कमलनामधेस्य श्रीनिवासनामधेस्य नागलक्ष्मीनामधेय पुत्रनामधेस्य श्रीवासनामधेस्य लक्ष्मीनामधेय पुत्रक्षेत्रस्य विष्णुवर्धनामधेस्य सीतामहालक्ष्मीनामधेय कलकटगोत्रस्य नरसिंहनामधेस्य सीतामहालक्ष्मी पुत्रगोत्रस्य कृष्णानामधेस्य रामनामधेय गौरवगोत्रस्य वेंकटेश्वरनामधेस्य जयनामधेय गौरवगोत्रस्य वेंकटेश्वरनामधेस्य चित्तमनामधेय गौरवगोत्रस्य रमेशनामधेस्य रामाजनामधेय जयनामधेस्य धर्मनामधेस्य त्रिवेणीनामधेय मंत्रगोत्रस्य त्रिवाजनामधेस्य कुमारनामधेय गौरवगोत्रस्य
मुरलीकृष्णनामधस्य महालक्ष्मीनामधस्य वेणुगोपालकृष्ण लक्ष्मीनामधस्य नामधस्य मुरलीकृष्ण लक्ष्मीनामधस्य वेणुगोपालकृष्ण मुरलीकृष्ण भाईदेवनामधस्य त्रिनामधस्य गणपतिनामधस्य रामनामधस्य गणपतिनामधस्य गणपतिनामधस्य विजयनामधस्य भानुमधस्य पाणिदेवनामधस्य गणपतिनामधस्य श्रीनिवासनामधस्य जयकृष्णामधस्य गणपतिनामधस्य श्रीनिवासनामधस्य नागेश्वरामधस्य नवनामधस्य गणपतिनामधस्य रामानामधस्य वीरेंद्रनामधस्य सुनीतनामधस्य अखिलनामधस्य देवानामधस्य जयश्रीनामधस्य मुरलीकृष्ण रामेश्वरामधस्य जयकृष्णामधस्य सर्वधस्य कृष्णामधस्य वेंकटेश्वरामधस्य वेणुगोपालकृष्ण रमेशनामधस्य नामधस्य गणपतिनामधस्य वीरवानामधस्य माधुरीनामधस्य मधुरीकृष्ण जातिनामधस्य नामधस्य सुनीतनामधस्य गणपतिनामधस्य वेणुगोपालकृष्ण गोपालनामधस्य देवीनामधस्य गणपतिनामधस्य वेणुगोपालकृष्ण कोटेश्वरामधस्य बालनामधस्य गणपतिनामधस्य नवनामधस्य विशालनामधस्य लक्ष्मीनामधस्य गणपतिनामधस्य नागार्जुनामधस्य नागार्जुनामधस्य स्वादेनामधस्य गणपतिनामधस्य वेणुगोपालकृष्ण जमदग्निनामधस्य ललितनामधस्य गणपतिनामधस्य कल्याणनामधस्य सत्यनारायणनामधस्य सुजातनामधस्य गणपतिनामधस्य वेणुगोपालकृष्ण चारुनामधस्य गणपतिनामधस्य गणपतिनामधस्य वेंकटेशनामधस्य विजयकुमारनामधस्य गणपतिनामधस्य साधनामधस्य सत्यवतीनामधस्य गणपतिनामधस्य नागेश्वरामधस्य विजयकुमारनामधस्य गणपतिनामधस्य भद्रनामधस्य गणपतिनामधस्य अक्षुनामधस्य रंगारामधस्य राजलक्ष्मीनामधस्य गणपतिनामधस्य लक्ष्मीनामधस्य रविन्द्रनामधस्य चंद्रबालनामधस्य रंगारामधस्य कृष्णनामधस्य गणपतिनामधस्य रमणनामधस्य माधवनामधस्य कोत्रनामधस्य अरुणानामधस्य शुक्लानामधस्य गणपतिनामधस्य ब्रजनामधस्य लक्ष्मीनामधस्य गायत्रीनामधस्य चंद्रनामधस्य गणपतिनामधस्य देवानामधस्य कृष्णनामधस्य गणेशनामधस्य त्रैलोक्यस्य देवानामधस्य राजनामधस्य धनामधस्य सनातन ब्रह्मजगतोद्भवस्य दुर्गापदानामधस्य राजेश्वरीनामधस्य रुद्राक्षोत्तस्य नारायणामधस्य लक्ष्मीनामधस्य नन्दनमधस्य हनुमन्तानामधस्य लक्ष्मीनामधस्य गोमलगतस्य कृष्णमूर्तिनामधस्य दुर्गानामधस्य गणपतस्य दुर्गेनामधस्य लक्ष्मीनामधस्य जन्मनामधस्य अंजनेनामधस्य राजेनामधस्य नन्दनमधस्य रामबाबानामधस्य नागेन्द्रभूषणकारानामधस्य मार्कण्डेयमधस्य दुर्गाप्रसादनामधस्य विमानामधस्य गणपतस्य नागोत्तनामधस्य रामादेवनामधस्य भद्रब्रह्मजगतस्य अशोकाचार्यनामधस्य लक्ष्मीभवानामधस्य गणपतस्य श्रीनामनामधस्य वेंकटनामधस्य वेंकटरामनामधस्य जगन्नाथस्य मलयनामधस्य कृष्णकुमारनामधस्य परतंत्रमहजगतस्य श्रीनिवासनामधस्य दलितनामधस्य वेणुगोपालकृष्ण सत्यनारायणनामधस्य सत्यवतीनामधस्य गुणनामधस्य उमामहेश्वरनामधस्य प्रमेयनामधस्य अवतारनामधस्य वेंकटनारायणनामधस्य वेंकटनामधस्य गणपतिनामधस्य राजगोपालनामधस्य ज्योतिनामधस्य विभूषणामधस्य प्रजानामधस्य वेंकटकुमारनामधस्य वेणुगोपालकृष्ण बालकृष्णनामधस्य वेंकटलक्ष्मीनामधस्य वेणुगोपालकृष्ण वेंकटेश्वरामधस्य लक्ष्मीनामधस्य दिनलभतस्य कुमारनामधस्य राधानामधस्य मुरलीकृष्ण कुटुंबनामधस्य स्वादेनामधस्य यावतस्य कुमारनामधस्य रजनीनामधस्य पवननामधस्य सत्यंबावनामधस्य तनुकुमारनामधस्य नन्दनमधस्य रविकुमारनामधस्य ज्योतिनामधस्य वेंकटनामधस्य यावतनामधस्य विशालनामधस्य कौण्डिन्यनामधस्य कौण्डिन्यमहाटवतस्य मङ्गलनामधस्य सुराजनामधस्य हरनन्दनमधस्य हरिप्रसादनामधस्य जयकुमारनामधस्य वेणुगोपालकृष्ण अंजनामधस्य सुभद्रानामधस्य वेणुगोपालकृष्ण वेणुभास्करनामधस्य रामनामधस्य रघुनामधस्य सत्यनारायणनामधस्य चन्द्रनामधस्य वेदबालकृष्ण वेंकटनामधस्य शतमनामधस्य वशिष्ठनामधस्य भोजनामधस्य संजीवनामधस्य जयवेंकटनामधस्य गणपतिनामधस्य रामप्रसादनामधस्य राजलक्ष्मीनामधस्य गणपतिनामधस्य वेंकटनामधस्य कृष्णकुमारनामधस्य रमणनामधस्य शेषकुमारनामधस्य राजलक्ष्मीनामधस्य वेणुगोपालकृष्ण रामनामधस्य नामधस्य गणपतिनामधस्य सत्यनारायणनामधस्य सरस्वतीनामधस्य गणपतिनामधस्य रंगधरनामधस्य लक्ष्मीनामधस्य रतिनामधस्य वेंकटेश्वरनामधस्य भवनामधस्य भास्करनामधस्य राजनामधस्य जगन्नाथनामधस्य नागप्रसादनामधस्य सोचारनामधस्य दुर्गनामधस्य श्रीनिवासनामधस्य नागरत्नामधस्य पंचमधस्य रामनामधस्य कल्याणनामधस्य निगतनामधस्य प्रजापतिनामधस्य लक्ष्मीकान्तनामधस्य राजेशनामधस्य स्वादेनामधस्य हरिशवतस्य मोहनामधस्य वरदनामधस्य वरदनामधस्य रामकृष्णानामधस्य सुगतलक्ष्मीनामधस्य गणपतिनामधस्य रामकृष्णानामधस्य विजयनामधस्य वरदनामधस्य रामचन्द्रनामधस्य भगवानामधस्य गणपतिनामधस्य फलानामधस्य नागार्जुनामधस्य गणपतिनामधस्य कमलनामधस्य वेंकटेश्वरनामधस्य कृष्णकुमारनामधस्य रामनामधस्य कृष्णानामधस्य कमलनामधस्य जलवतस्य वटारनामधस्य वेंकटरामनामधस्य वेंकटनामधस्य कृष्णानामधस्य इंद्रनामधस्य वेंकटनामधस्य रामनामधस्य रामनामधस्य वेंकटनामधस्य नागेन्द्रनामधस्य वेंकटरामनामधस्य वेंकटनामधस्य माधवनामधस्य चन्द्रनामधस्य वेंकटनामधस्य कृष्णनामधस्य कृष्णनामधस्य मुद्रनामधस्य मुरारनामधस्य पद्मनामधस्य रघुनामधस्य कृष्णनामधस्य जगन्नामधस्य वशिष्ठनामधस्य वेंकटनामधस्य वाणीनामधस्य राघवनामधस्य गणपतिनामधस्य पार्वतीनामधस्य सत्यनारायणनामधस्य भगवानामधस्य लक्ष्मीनामधस्य भगवानामधस्य विष्णुनामधस्य वेंकटनामधस्य कुमारनामधस्य रामकृष्णामधस्य नारायणनामधस्य
नामधस्य राजदेव नामधस्य स्वामी नामधस्य विद्रोहस्य अनंतमस्ता नामधस्य नामधस्य इंद्रवस्य नामधस्य सुरेंद्र नामधस्य नामधस्य जमार नामधस्य लक्ष्मी कृष्ण नामधस्य नामधस्य नारायण नामधस्य नामधस्य शिवशंकर नामधस्य श्रीकांत नामधस्य नामधस्य देवराज नामधस्य रावणी नामधस्य अजय कुमार नामधस्य सौजन्य नामधस्य नामधस्य सतीश नामधस्य त्रिदेवी नामधस्य विद्यावतस्य विनय नामधस्य प्रियंका नामधस्य नामधस्य मणिदत्तामय नामधस्य लीलावती नामधस्य नामधस्य भारवतस्य नामधस्य विजयवतस्य नामधस्य नामधस्य उल्लावतस्य नामधस्य इंद्रावतस्य नामधस्य नामधस्य कृष्ण नामधस्य सावित्री नामधस्य माधवतस्य विजयवतस्य नामधस्य नागमणि नामधस्य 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 भास्कर नामधस्य प्रसन्न नामधस्य विजयवतस्य हनुमंतराव नामधस्य नामधस्य विजयवतस्य कृष्ण नामधस्य नामधस्य विजयवतस्य नामधस्य नागमणि नामधस्य विजयवतस्य राजा नामधस्य माधव नामधस्य विजयवतस्य विजय नामधस्य नामधस्य माधव नामधस्य भगवान नामधस्य विजयवतस्य बसवेश्वर नामधस्य महालक्ष्मी नामधस्य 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 वेंकटराव नामधस्य नामधस्य रामदेव नामधस्य लक्ष्मी नामधस्य नामधस्य वडिवादी नामधस्य धनलक्ष्मी नामधस्य वडिवादस्य किशोर नामधस्य नारायण नामधस्य नामधस्य रामदास नामधस्य भगवान नामधस्य पार्वतस्य भोजन नामधस्य नागलक्ष्मी नामधस्य पार्वतस्य राजन नामधस्य सत्य नामधस्य मधुरवतस्य निर्वाद नामधस्य महादेव नामधस्य निर्मलवतस्य रमणीय नामधस्य राजलक्ष्मी नामधस्य पार्वतस्य आंजनेय नामधस्य वेंकटराव नामधस्य पार्वतस्य वेंकटराव नामधस्य कोटीश्वर नामधस्य पार्वतस्य विजय नामधस्य रामदेव नामधस्य चंद्रवतस्य ब्रह्मण्य नामधस्य कृष्णमय नामधस्य हरभद्रस्य ब्रह्मजगतस्य कृष्णमोहन नामधस्य वेंकटविजय नामधस्य चंद्रवतस्य निर्वाद नामधस्य महादेव नामधस्य जगतवतस्य राजेंद्र नामधस्य सुभाष नामधस्य नामधस्य रामदेव नामधस्य नमोन नामधस्य कृष्ण नामधस्य केवल नामधस्य पार्वतस्य नगेंद्र नामधस्य नागराज नामधस्य बालचंद्रवतस्य नागराज नामधस्य देवदेव नामधस्य नागराज नामधस्य वेंकटनामधस्य विजय नामधस्य देवदेवस्य रामकृष्ण नामधस्य दीपा नामधस्य हरि नामधस्य अभय नामधस्य श्वेता सुधा नामधस्य देवदेवस्य वेंकटनामधस्य नामधस्य लक्ष्मी नामधस्य नामधस्य बंगार नामधस्य नागमनामधस्य देवदेवस्य पुलार नामधस्य श्रावणी नामधस्य देवदेवस्य श्रीवारी नामधस्य कृष्णकुमार नामधस्य देवदेवस्य वेंकटनामधस्य विजय नामधस्य हरिवतस्य श्रीकर नामधस्य विष्णु नामधस्य नामधस्य निर्वाणी नामधस्य अनुराध नामधस्य पुलारवतस्य महार नामधस्य रावणी नामधस्य देवदेवस्य वेंकटेश्वर नामधस्य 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 वेंकटनारायण नामधस्य जगन्नाथ नामधस्य नामधस्य रामकृष्ण नामधस्य उदाहरण नामधस्य वेंकटेश्वर नामधस्य नामधस्य नागमण नामधस्य वेंकटेश्वर निर्वाण नामधस्य भगवान नामधस्य वेंकटेश्वर जगन्नाथ नामधस्य मान नामधस्य देवदेवस्य द्वार नामधस्य विभाग नामधस्य वेंकटेश्वर नामधस्य कुमार नामधस्य देवदेवस्य उदाहरण नामधस्य लक्ष्मी नामधस्य देवदेवस्य कृष्ण नामधस्य दरस्य नामधस्य देवदेवस्य वेंकटेश्वर नामधस्य कृष्ण नामधस्य वेंकटेश्वर कृष्ण नामधस्य विदर्भस्य वेंकटेश्वर नामधस्य देवदेवस्य देवदेवस्य नामधस्य नामधस्य सुंदरस्य वक्रस्य वेंकटेश्वर कुमार नामधस्य नागराज नामधस्य नागेश्वर नामधस्य नागराज देवदेवस्य आदिदेव नामधस्य वेंकटेश्वर कुमार नामधस्य वेंकटेश्वर नामधस्य कल्याणी नामधस्य वेंकटेश्वर राधा कृष्ण पुत्र नामधस्य देवदेवस्य रामनाथ नामधस्य कस्तूरी नामधस्य पार्वतस्य नामधस्य अभिदेव नामधस्य नामधस्य वेंकटेश्वर नागराज पुत्र नामधस्य देवी नामधस्य नरेंद्र नामधस्य नामधस्य वेंकटेश्वर नामधस्य भगवान नामधस्य जगतवतस्य प्रवीण नामधस्य जगन्नाथस्य प्रभुवतस्य वेंकटेश्वर नामधस्य नामधस्य वेंकटेश्वर नामकृष्ण नामधस्य राजेश्वरी नामधस्य नामधस्य हेमंत नामधस्य जगदानंद नामधस्य प्रभुवतस्य वेंकटेश्वर नामधस्य लक्ष्मी नामधस्य वेंकटेश्वर मुरलीकृष्ण नामधस्य ज्योति नामधस्य वेंकटेश्वर नामधस्य भगवान नामधस्य वेंकटेश्वर नामधस्य त्रिदेवी नामधस्य वेंकटेश्वर सावित्री नामधस्य शिवाजी नामधस्य नामधस्य वेंकटेश्वर वेंकटेश्वर नामधस्य नामधस्य वासुदेवस्य रामकृष्ण नामधस्य नामधस्य पार्वतस्य रामकृष्ण नामधस्य स्वामी नामधस्य भगवानस्य राधाकृष्ण नामधस्य श्री चक्रदेवस्य नामधस्य रामराव नामधस्य रामचंद्र नामधस्य भगवतस्य श्रीकांत नामधस्य सुदय नामधस्य पार्वतस्य दुर्गादेवी नामधस्य दुर्गा भवन नामधस्य नागेश्वर नामधस्य नामधस्य पुण्यावती नामधस्य नामधस्य पार्वती नामधस्य जगन्नाथस्य सुदेव नामधस्य नरेंद्रवतस्य नामधस्य कुमार नामधस्य कश्यपवतस्य सत्यनारायण नामधस्य महालक्ष्मी नामधस्य कश्यपवतस्य रामवार नामधस्य नामकुमार नामधस्य नागवतस्य रामकृष्ण नामधस्य नामधस्य जगन्नाथस्य नामधस्य तिरुवेणी नामधस्य वेंकटेश्वर वेंकटेश्वर नामधस्य देवदेव नामधस्य बड़भारतस्य निर्वाद नामधस्य महाबल नामधस्य बड़भारतस्य पंडित नामधस्य नामधस्य वेंकटेश्वर यमराज नामधस्य रानी नामधस्य गंधर्वतस्य कुमार नामधस्य लक्ष्मीकांत नामधस्य वेंकटेश्वर पार्वतस्य निर्वाद नामधस्य सुधीर नामधस्य वेंकटेश्वर कृष्ण नामधस्य नामधस्य माधव नामधस्य नामधस्य नागन नामधस्य वेंकटेश्वर नामधस्य दड़पे नामधस्य वेंकटेश्वर नामधस्य विजय नामधस्य वेंकटेश्वर नामधस्य नामधस्य पार्वतस्य नामधस्य देवदेव नामधस्य भगवानस्य निर्वाद नामधस्य रानी नामधस्य वेंकटेश्वर नामधस्य वेंकटेश्वर कृष्ण कुमार नामधस्य वेंकटेश्वर नामधस्य शिवकृष्ण नामधस्य
सुब्बानामधस्य वेंकटलक्ष्मी नामधस्य वज्रपुत्रस्य दर्शनामधस्य सुष्मानामधस्य गंगाधरपुत्रस्य दर्शनामधस्य वेंकटनामधस्य हनुमंतरामधस्य राजेश्वरी नामधस्य वेंकटनामधस्य संदीपनामधस्य वेंकटनामधस्य कामरामधस्य रंगाधरनामधस्य वेंकटनामधस्य वेंकटनामधस्य गायवस्करामधस्य वेंकटनामधस्य हनुमंतरामधस्य देवीनामधस्य गायवस्करामधस्य चंद्रकामधस्य वेंकटनामधस्य धन्यवादनामधस्य विजयनामधस्य आदित्यनामधस्य मधुनामधस्य देवीनामधस्य वेंकटनामधस्य रामायणामधस्य इंद्रनामधस्य मलवधस्य नागायनामधस्य कल्पनामधस्य कर्मनामधस्य श्रीनारायणामधस्य पद्मावतीनामधस्य वेंकटनामधस्य देवनामधस्य विजयनामधस्य कृष्णकुमारनामधस्य छोटीबालवधस्य नागरीनामधस्य भगवानामधस्य चंद्रवधस्य रामचंद्रनामधस्य विजयनामधस्य नमवधस्य कृष्णनामधस्य वल्लभनामधस्य जयनामधस्य अप्पानामधस्य विजयनामधस्य कर्मनामधस्य जयनामधस्य लक्ष्मीनामधस्य वरदवधस्य नारायणामधस्य सौभाग्यनामधस्य जयवधस्य आनीनामधस्य मेरीनामधस्य वरदवधस्य नागवधस्य राजानामधस्य जयवधस्य साहित्यनामधस्य भगवानकृष्णनामधस्य वरदवधस्य नगेशबाबनामधस्य नागश्रीनामधस्य गणवधस्य जयवधस्य रामादेवनामधस्य कमलनामधस्य गोविंदनामधस्य वेंकटविजयकुमारनामधस्य जयवधस्य वेंकटकृष्णनामधस्य लक्ष्मीनामधस्य वरदवधस्य मुक्तनामधस्य राजेनामधस्य पार्वतस्य महामंगलनामधस्य पूर्वभवानामधस्य दुर्गाभवानामधस्य यलवधस्य नरवधनामधस्य नारायणामधस्य गणवधस्य रामानुजनामधस्य गोविंदकुमारनामधस्य जयवधस्य कृष्णनामधस्य नागवचनामधस्य नामधस्य वेंकटनामधस्य नरवधस्य राजेश्वरीनामधस्य वेदनामधस्य वेंकटेश्वरनामधस्य सुशैलनामधस्य वरदवधस्य वेदामतनामधस्य कृष्णकुमारनामधस्य वेदेन्द्रवधस्य नागेश्वरनामधस्य भद्रनामधस्य जयनामधस्य केशवनामधस्य ज्योतिनामधस्य वरदवधस्य गुरुप्रधानामधस्य प्रधानामधस्य वेंकटनामधस्य जयनामधस्य वसन्तनामधस्य गणवधस्य जगारामनामधस्य जयनामधस्य कृष्णकुमारनामधस्य वेदवधस्य नागेश्वरनामधस्य कोटीश्वरीनामधस्य प्रभद्रवधस्य भोगनामधस्य वेंकटनामधस्य जयवधस्य रामबाबनामधस्य जयगणनामधस्य कमलनामधस्य लक्ष्मीनारायणामधस्य नागनामधस्य कमलवधस्य हनुमंतनामधस्य जयकुमारनामधस्य जयवधस्य राममोहनामधस्य शुक्रानामधस्य वरदवधस्य वेंकटेश्वरनामधस्य जयवधनामधस्य वरदवधस्य त्रिभुवनामधस्य कल्याणामधस्य वरदवधस्य भोजनामधस्य रंगमनामधस्य जयनामधस्य अरुणानामधस्य वरदवधस्य वेंकटेश्वरनामधस्य रामादेवनामधस्य कमलनामधस्य आंजनेयनामधस्य वेंकटेश्वरनामधस्य देवकीनामधस्य कमलनामधस्य वेंकटेश्वरनामधस्य यमुनानामधस्य चित्रपटवधस्य नरसिंहनामधस्य कृष्णकुमारनामधस्य वरदवधस्य जयनामधस्य दुर्गानामधस्य वरदवधस्य रामनामधस्य नमोनामधस्य वरदवधस्य नामधस्य वेंकटनामधस्य नमोनामधस्य वेंकटेश्वरनामधस्य दुर्गानामधस्य भारतवधस्य नामधस्य भगवानामधस्य वरदवधस्य रामकृष्णनामधस्य नागनामधस्य वरदवधस्य त्रिवनामधस्य लक्ष्मीनामधस्य वरदवधस्य नागेन्द्रनामधस्य वाणीनामधस्य श्रीवस्त्रवधस्य माधवनामधस्य राजेश्वरीनामधस्य नववधस्य गैरवनामधस्य रत्ननामधस्य गणवधस्य श्रीवादानामधस्य पद्मावतीनामधस्य गणवधस्य गोपालकृष्णनामधस्य सिन्दूरानामधस्य गणवधस्य आंजनेयनामधस्य रत्ननामधस्य ताडिवधस्य वेणुगोपालनामधस्य सुधारानामधस्य बलवधस्य किशोरकुमारनामधस्य नन्दनामधस्य वनवधस्य विजयनामधस्य वेंकटनामधस्य जलनामधस्य वेंकटनामधस्य लीलावतीनामधस्य नववधस्य नारायणनामधस्य राधानामधस्य रामनामधस्य सीतारामनामधस्य जयवधनामधस्य जयवधस्य हनुमंतरामधस्य राणीनामधस्य जयवधस्य रामकृष्णनामधस्य नागनामधस्य जयवधस्य वेंकटेश्वरनामधस्य विजयनामधस्य जयवधस्य वेंकटनामधस्य ज्योतिनामधस्य जयवधस्य जयवधस्य ज्योतिनामधस्य फुलवधस्य वेंकटेश्वरनामधस्य कृष्णवेणामधस्य वरदवधस्य कृष्णनामधस्य माधवीनामधस्य कमलनामधस्य वेणुवानामधस्य जयवधनामधस्य विजयवधस्य वेंकटकृष्णनामधस्य जयवधस्य वेंकटेश्वरनामधस्य राधानामधस्य नववधस्य दुर्गानामधस्य लक्ष्मीनामधस्य गंगाधरवधस्य विजयनामधस्य नागनामधस्य पार्वतस्य राजगणनामधस्य अनुषानामधस्य सर्व అయిపోయింది కూర్చో అశ్వవైవానవైవానస్య వైవానవదస్య వెంకటేశ్వరనామధस्य కళ్యాణనామధस्य కమలనామధस्य మంత్రానామధस्य వేణానామధस्य కోమలవదస్య రామకోటినామధस्य మాధవీనామధस्य మాధవవదస్య రామకృష్ణనామధस्य నాగనామధस्य నామవదస్య వెంకటేశ్వరనామధस्य వెంకటనామధस्य హనుమవదస్య నిత్యజగన్నామధस्य లక్ష్మీనామధस्य వైవానవదస్య జడవదనామధस्य పద్మావతీనామధस्य రామవదస్య యవనవదస్య వరదానామధस्य తన్నమనామధस्य రామవదస్య జగన్నామధस्य ఆంజనేయనామధस्य రామనామధस्य రామవదస్య మహాదేవదస్య ప్రధానామధस्य लक्ष्मीनामधस्य गणवधस्य वेंकटेश्वरनामधस्य वेंकटनामधस्य वेंकटनामधस्य कोटनामधस्य वाणीनामधस्य जननामधस्य विजयनामधस्य विजयनामधस्य गणवधस्य वन्दनामधस्य राजनामधस्य नारायणामधस्य आंजनेयनामधस्य वसन्तनामधस्य छत्रवधस्य नन्दकुमारनामधस्य सुतेनामधस्य महादेवनामधस्य जगदीशनामधस्य विजयनामधस्य जयवधस्य वेंकटेश्वरनामधस्य पल्लवनामधस्य अभयनामधस्य स्वप्रधानामधस्य वेंकटनामधस्य लक्ष्मीकुमारनामधस्य वेंकटनामधस्य मुक्तेवानामधस्य जयकुमारनामधस्य गणवधस्य जय रामभद्र रामभद्र लक्ष्मी भवानामधस्य नमोनामधस्य
गोविन्दनामधस्य रजनीनामधस्य नगरवत्रस्य गोविन्दनामधस्य गोविन्दनामधस्य चन्द्रवत्रस्य अजोगरनामधस्य भागरेनामधस्य कमलवत्रस्य हरिकृष्णनामधस्य सुराजनामधस्य गौरवत्रस्य रवैनामधस्य सुराजनामधस्य देवालवत्रस्य रामारामधस्य वेङ्कटरामनामधस्य जयवालवत्रस्य सत्यवीरके सुधाकरनामधस्य निगानामधस्य भजवरवत्रस्य भजकरनामधस्य रक्तनामधस्य यज्ञवत्रस्य नागरनामधस्य कृष्णनामधस्य यज्ञवत्रस्य वेङ्कटनामधस्य स्वाधीनामधस्य गुरुवत्रस्य राजेश्वरनामधस्य रामारामधस्य जन्मवत्रस्य गावनामधस्य रामनामधस्य गुरुवत्रस्य प्रसादामधस्य रक्तनामधस्य कर्मवत्रस्य कृष्णकुमारनामधस्य लंबोमेनामधस्य भगवतमहावत्रस्य सत्यनारायणराजनामधस्य सुदेवनामधस्य धर्मवत्रस्य नागकृष्णनामधस्य वेङ्कटनामधस्य जन्मवत्रस्य महेश्वरनामधस्य नामधस्य वेङ्कटेश्वरनामधस्य सुकुमारनामधस्य वेङ्कटेश्वरस्य कृष्णनामधस्य भागनामधस्य काकवत्रस्य देवालनामधस्य वाणीनामधस्य लक्ष्मीनरसिंहनामधस्य लक्ष्मीनामधस्य भाद्रदत्तवत्रस्य वेङ्कटरत्नालयनामधस्य दानामधस्य धर्मवत्रस्य बलरामनामधस्य श्रावणीनामधस्य अंकिता भक्तवत्रस्मिनागन्तवामधस्य सुराजनामधस्य धर्मवत्रस्य वेङ्कटेश्वरनामधस्य वेङ्कटरामहासीतारामनामधस्य हेमन्तवत्रस्य विष्णुप्रसादनामधस्य श्रीदेवीनामधस्य बलवत्रस्य रेड्डीनामधस्य रङ्गमनामधस्य हेमन्तवत्रस्य दिनेन्द्रनामधस्य नागकृष्णनामधस्य चित्रवत्रस्य वेङ्कटरामनामधस्य लक्ष्मीवसुन्धरादेवीनामधस्य जयपुरवत्रस्य राजकृष्णनामधस्य गोपनामधस्य जयपुरवत्रस्य कृष्णनामधस्य श्रावणीनामधस्य विडवालवत्रस्य वेङ्कटेश्वरनामधस्य टोणमनामधस्य पार्वतस्य जगारामनामधस्य निगमनामधस्य पार्वतस्य लताकुमारनामधस्य जयरामकृष्णनामधस्य जयवरमस्य वनामधस्य रामारामनामधस्य लक्ष्मीनामधस्य नागमन्त्रवत्रस्य दत्तनामधस्य विच्चमनामधस्य वनामधस्य हरीश्वरनामधस्य पद्मावतीनामधस्य नागवत्रस्य रमेशनामधस्य मन्त्रनामधस्य भद्रदत्तवत्रस्य नगराजनामधस्य नागकृष्णनामधस्य गोविन्दवत्रस्य वेङ्कटेश्वरनामधस्य अमृतकुमारनामधस्य जयनामधस्य राधानामधस्य रत्ननामधस्य पद्मवत्रस्य गोवर्धनामधस्य कृष्णकुमारनामधस्य वल्लभवत्रस्य कृष्णनामधस्य कृष्णमनामधस्य नारायणवत्रस्य रामकृष्णनामधस्य भाग्यरत्नामधस्य रमणवत्रस्य नागाक्षरनामधस्य न्यायनामधस्य कुमारनामधस्य गङ्गाधरवत्रस्य मननम्बेनामधस्य रामनामधस्य जयपुरवत्रस्य जयवरमस्य अनुराजरत्नामधस्य शान्तकुमारनामधस्य रमणवत्रस्य जमनेनामधस्य आञ्जनेयनामधस्य दाविदनामधस्य मालान्तरवत्रस्य रूपारामनामधस्य कृष्णकुमारनामधस्य वालान्तरवत्रस्य विशुकुमारनामधस्य रत्नेन्द्रनामधस्य कमलमाचान्तरवत्रस्य गोपीकुमारनामधस्य नवीकृष्णकुमारनामधस्य जनरवत्रस्य जनदज्जयनामधस्य रामनामधस्य विडवालवत्रस्य वेङ्कटनामधस्य जोगारामनामधस्य रजरवत्रस्य कृष्णानामधस्य पद्मावतीनामधस्य नागरवत्रस्य जनरवत्रस्य कृष्णानामधस्य सत्य सरस्वतीनामधस्य नागरवत्रस्य वरुणवत्रस्य नागेश्वरनामधस्य कृष्णलीलानामधस्य वरुणवत्रस्य देवालयनामधस्य कृष्णनामधस्य नागरवत्रस्य नडिभट्टवत्रस्य स्पन्दनामधस्य सत्यानामधस्य सोमनामधस्य विडवालवत्रस्य नागेश्वरनामधस्य वरुणनामधस्य विडवालवत्रस्य नरसिंहनामधस्य विजयलक्ष्मीनामधस्य पार्वतस्य कृष्णनामधस्य दुर्गानामधस्य विडवालवत्रस्य वडीश्वरनामधस्य शोभ्रगानामधस्य कालिकानामधस्य गणपवत्रस्य वेङ्कटेश्वरनामधस्य नागेश्वरनामधस्य नागरवत्रस्य दुर्गानामधस्य कृष्णवादनामधस्य रामादेवनामधस्य सावणपस्य विडवालवत्रस्य जनवादनामधस्य रामादेवनामधस्य सावणपस्य विडवालवत्रस्य जनवादनामधस्य दुर्गानामधस्य सावणपस्य कङ्कनामधस्य कृष्णाञ्जनेयनामधस्य राजेश्वरीनामधस्य सावणपस्य विडवालवत्रस्य रामारामनामधस्य संयुक्तनामधस्य सावणपस्य विडवालवत्रस्य रामभावनामधस्य नामधस्य सावणपस्य जनवादनामधस्य गोपीकृष्णनामधस्य नागरत्नामधस्य सावणपस्य चरभोगवत्रस्य नागयनामधस्य रामान्यनामधस्य दत्तवत्रस्य कृष्णदासनामधस्य विजयलक्ष्मीनामधस्य सावणपस्य नववत्रस्य वेङ्कटनामधस्य राजलक्ष्मीनामधस्य गौणवत्रस्य नवीनकुमारनामधस्य लक्ष्मीनामधस्य रजवत्रस्य रामनामधस्य नागरत्नामधस्य मीनवत्रस्य अनन्तरामनामधस्य रामादेवनामधस्य मीनवत्रस्य रामनामधस्य सुरेनामधस्य कमलनामधस्य कृष्णनामधस्य भाग्यनामधस्य नागरवत्रस्य नागरनामधस्य विजयलक्ष्मीनामधस्य चक्रवत्रस्य गुरुप्रसादनामधस्य राजलक्ष्मीनामधस्य नागरवत्रस्य वल्लभवत्रस्य नागेश्वरकोटीश्वरनामधस्य नागेश्वरनामधस्य नागरवत्रस्य रामारामधस्य नामारामधस्य सुराजनामधस्य पार्वतस्य कृष्णारामधस्य जगन्नाथस्य वल्लभवत्रस्य सीतारामनामधस्य नागेन्द्रनामधस्य गौरवत्रस्य रामभावनामधस्य कृष्णकुमारनामधस्य गौरवत्रस्य वल्लभवत्रस्य देवालयनामधस्य सीतारामनामधस्य गौरवत्रस्य भागीरथवत्रस्य देवनामधस्य देवीनामधस्य गौरवत्रस्य वेङ्कटवरप्रसादनामधस्य सुचारनामधस्य चन्द्रवत्रस्य वेङ्कटेश्वरनामधस्य कवितानामधस्य दत्तनामधस्य कृष्णानामधस्य लक्ष्मीनामधस्य जगन्नाथवत्रस्य देवालयनामधस्य ज्योतिनामधस्य ताण्डववत्रस्य राजनामधस्य लक्ष्मीनामधस्य वल्लभवत्रस्य वेङ्कटेश्वरनामधस्य पद्मावतीनामधस्य चन्द्रवत्रस्य रमेशनामधस्य हेमानामधस्य गौरवत्रस्य जनकनीलवत्रस्य सुपाठवनामधस्य वाणीनामधस्य गौरवत्रस्य जनकनवत्रस्य अनन्तभागवतस्य आदिलक्ष्मीनामधस्य कमलनामधस्य जनवादनामधस्य मालेश्वरीनामधस्य शिवकृष्णनामधस्य वेङ्कटकृष्णवेङ्कटनामधस्य साईबाबानामधस्य नागप्रवीणकुमारनामधस्य कोमलकार्तिकनामधस्य ज्ञानेश्वरनामधस्य वृषभवत्रस्य रविप्रसादनामधस्य
शैववाणी नामधेयः द्वारप्रकार नामधेयः तरुण नामधेयः तरुकुमार नामधेयः प्रशांत नामधेयः पेरेन्द्र गोत्रोद्भवस्य नागेश्वर नामधेयः भद्रम नामधेयः क्षेमस्थैर्य धैर्य विजयाभय आरोग्यैश्वर्याभि महापञ्चाष्टकाम्याब्धवदत्यर्थ श्री प्रभुराम्बिकादवेद रामलिङ्गेश्वरस्वामिदेवत यदा सत्ये एकवाराभिषेकाञ्च करिष्ये उत्तरखण्डेश्वराय नमो नमः निर्माल्यमसृत्य ओम मित्रत्य ओम ध्यान नमः शुभं शान्तं जगन्नाथ लोकानुग्रहकारणं शुभमयं वन्दे शिकाराय नमो नमः श्री प्रभुराम्बिकादवेद रामलिङ्गेश्वरस्वामिदेवताभ्यो नमो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धराजवल्यं समर्पयामि शरणस्नपयामि स्नां नमो ओम नमो भगवते रुद्राय ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रवन्यः उदोराय नमो नमः नमस्ते स्तुतिन्दने बाहुभ्यां वदते नमो नमः यादयस्ते वदभातिं भवते धवः शिवालव्यायादवदयादोर्धरणे यादयरुष्टवादरोभवनावागहने दयानस्तनवागन्तवयागनन्दावयागधेयवनङ्गरहन्त्रहस्ते भवदस्तवेधवाङ्कत्रदाङ्गर माध्यवन्ते पुरणं जगदगनवदसात्वागदाष्टावधावने यथानस्तर्वाव्यक्त्यगदयह्मकं तमनासो अद्यवहतभक्ता प्रतमोधैर्याभिषक अहेमस्तदर्वाहन्यं महेन्द्रवाहास्य यागदान्यः काव्यस्नां रोहरणवदवभृष्टमङ्गलः मे जयमानो रुद्रा आभेत्वा दीक्षितादृशरावैशङ्कं हेदेवहेमत्यावदत्पदेन क्रीवाविलवदः उदयं भवान्तरं मुद्रन्वार्यः मेनं कृष्णाभूतानि श्रद्धृष्णामुदयानः वासुदेव क्रीवाय द्राक्षाय मद्रेः अतोय तदत्वारोहङ्गभ्यो वरन्दमानः नमस्ते स्वामिधाय अनादिनाय पुष्करे हे वाभ्यां मदे नमः भवभ्यां नमः महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय रुद्राय त्रिकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय महादेवाय नमो नमः भगवान्यवाहवे जनान्यजनां जपदे नमो नमः वृक्षाभ्यो नमो नमः